सप्ततितमं दशकं 70 सुदर्शनशापमोक्षं तथा शङ्खचूड अरिष्टवधम्। इति त्वयि रसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिका कमितुरम्बिका कानने समेत्य भवता समं निशिनिषेव्य दिव्योत्सवम् सुखं सुशुभुरग्रसीत् व्रजपमुग्रनागस्तदा समुन्मुखमदोल्मुखैः अभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्यपस्पर्शतम् बभौ स च निजां तनुं समुपसाद्य वैद्याधरीं सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहसं तैह मां व्यधुर्वाहसं भवत्पदसमर्पणात् अमलतां गतोऽस्मीत्यसौ स्तुवन्निजपदं ययौ व्रजपदं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारधनदानुगः स किल शङ्खचूडो बलाः अतिधृतमनुधृतः तमथ मुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्या ददाः दिनेषु च सहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतम् भवन्तमरीदृशाम् अमृतपारणादायिनं विचिन्त्य किमुनालपन् विरहतापिता गोपिकाः भोजराजभृतकस्त्वत कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्टुनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोऽथ जगति धृतिहारी मूर्तिमेष बृहतीं प्रददानः पङ्क्तिमाशु परिघूर्ण्य पशूनां छन्दसां निधिमवाप भवन्तम् तुङ्गशृङ्गमुखमाश्वभियन्तं सङ्गृह्यरभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्नमदयः सुरलोकम् चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्याम् वर्धते च वृषचेतसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरम् वीक्ष्यतामयमिहोक्ष विभेदी इत्थमातः हसितैः सह गोपैः गेहगस्त्वमववात पुरेश सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा श्री गुरुवायूरप्पा शरणं श्री हरये नमः।